Namaskaram. Myself P. Karthikeya Abhiram from Hyderabad. My Guru Garu's name is Srimati Nallan Chakravartula Ramadevi Garu. Today I am going to tell Aditya Hridayam Shloka category. सदा सवितृमंडल मध्यवर्ती नारायण सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटिहारी हिरण्मयोऽबुद्धदशङ्खचक्रः ततोरुद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चक्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वानरेण वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयापं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमोत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वैव स्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिकभास्तिभिः एष ब्रह्मादि विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दृढकालो यमः सोमो यपाम्पतिः पितरो वसवस्साध्याय श्रीनो मरुतो मनो वायुर्वन्यः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूषा कमस्तिमान् सुवर्णशोभानु हिरण्यरेतादिवाकरः हरितश्वसहस्राचिः सप्तसप्तमरीचिमान् तिमिरोन्नरशम्भुः त्वष्टामर्तनञ्चुमान् हिरण्यगर्भशिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खाशिशिराशनः विलोभनादस्तमो बीडिरुक्तिजुस्सामपारगः कनमश्रीरूपामित्रो विङ्गवीडिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापलः कविर्विश्वमहातेज रक्तसर्वभोगवः नक्षत्रग्रहताराणामरिपो विश्वभावनः तेजसां तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरे पश्चिमे गिरे नमः ज्योतिर्गणानां पतये दयाधिपतये नमः जयाय जयभद्राय हत्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय आदित्यवर्चसे भास्वते सर्ववक्षाय रौद्राय वक्षे नमः तमोज्ञाय मज्ञाय शत्रुघ्नाय अमितात्मने कृतघ्नाय देवाय ज्योतिषाम्पदये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव श्रुति प्रभुः पायत्येष पत्येष वर्षत्येष गवास्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यान् कृत्यानि लोकेषु सर्वेषु वे प्रभुः येन पापच्च कुच्चेषु कान्तारेषु वेषु च कीर्तयन् पुरुषः कस्मिन्नासीतैरागव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् जने महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च रागतम् एतच्छुत्वा महातेजनष्टशोको भवत्तदा धारयामास सुप्रीतो रागः प्रयतात्मवान् आदित्यं प्रेक्ष्य दत्त्वा तु परमहर्षमवाप्तवान् तिराजनं सुरभूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य दुष्टात्मा युद्धाय समुपागमत् सर्वयत्नेनवादावदेशसिद्धुतो भवत् तैरवदनीक्षरामम् उदितमना परमं प्रविश्यमानः निशीचरपति संशयं विदित्वा सुरगणमन्त्रिगतो वचस्त्वरेति आदित्य हृदयं सम्पूर्ण